राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वान् नरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनं जयावहं जपे नित्यम् अक्षयं परमं शिवम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतं पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मको ह्येष्य तेजस्मी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुः शिवः स्कन्दः प्रजापतिः महेन्द्रो दनः कालो यमः स्योमो ह्यपाम्पतिः। पितरो वसवः साध्यौ अश्विनो मरुतो मनुः वायुर्वह्निः प्रजाप्राणः ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः स्वर्णरेता दिवाकरः। हरिदस्वः सहस्रार्त्री सप्तसप्तिर्मरीचिमान् तिमिरोन्मदनः शम्भुः त्वष्टाः मार्ताण्डांशुमान् हिरण्यगर्भः शिशिरः तपनो भास्करो रविः। अग्निगर्भो अदितेः पुत्रः शङ्खः शिशिरनाशनः। व्योमनादस्तमो भेदी ऋग्यजुषामपारगः। घनवृष्टिरपामित्यो विन्ध्यवीधि प्लवङ्गमः। आतपे मण्डले मृत्युः पिङ्गळः सर्वतापनः। कविर्विश्वो महातेजो रक्तः सर्वभवोद्भवः। नक्षत्रः ग्रहताराणाम् अधिपो विश्वभावनः। तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दीनाधिपतये नमः। जयाय जयभद्राय हर्व्यश्याय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नमो उग्राय वीराय सारंगाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोज्ञाय हिमज्ञाय शत्रुज्ञाय अमितात्मने कृतघ्नज्ञाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय वह्नये विश्वकर्मणे नमोस्तमो अभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तदैव सृजति प्रभुः। पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः। एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणां। वेदाश्च क्रतवश्चैव क्रतूनां फलमेव च
यानि कृत्यानि लोकेषु सर्वाण्येषु रविः प्रभुः येन मापस्रुकुच्चेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघवा पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम् एतत् त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि अस्मिन् क्षणे महाबाहो रावणं त्वं वदिष्यसि एवमुक्त्वा तदागस्त्यो जगाम च यदागतम्।